दशमस्कन्धः अतैकाशीतितमोऽध्यायः 81st chapter रागं सोहिनी। श्रीशुक उवाच स इत्थं द्विजमुख्येन सह सङ्कतयन्नरिः सर्वभूतमनोभिज्ञः स्मयमान उवाच तम् ब्रह्मण्यो ब्राह्मणम् कृष्णः भगवान् प्रहसन् प्रियम् प्रेम्णा निरीक्षणेनैव प्रेक्षन् खलु सदाम् गतिः। श्रीभगवानुवाच किम् उपायनमानीतम् ब्रह्मण्ये भवता गृहात् अन्वपि उपाहृतम् भक्तैः प्रेम्णा भूर्येव मे भवेत् भूर्यपि अभक्तो प्रकृतम् न मे तोषाय कल्पते पत्रम् पुष्पम् यो मे भक्त्या प्रयच्छति तदहं प्रत्युपकृतम् अश्नामि प्रयतात्मनः इत्युक्तोऽपि द्विजस्तस्मै व्रीडितः पतये श्रियः पृथुकः प्रश्रुतिम् राजन् न प्रायच्छद् अवाङ्मुखः सर्वभूतात्मदृक्साक्षात् तस्यागमनकारणम् विज्ञाय चिन्तयन्नायम् श्रीकामो माभजत्पुरा पत्या पतिव्रतायास्तु सखा प्रियचिकीर्षया प्राप्तो मामस्य दास्यामि सम्पदो मर्त्य दुर्लभाः इत्थम् विचिन्त्य वसनात् चीरबन्धा द्विजन्मनः स्वयं जहार किमिदम् इति पृथुकतण्डुलान् ननु एतत् उपनीतम् मे परमप्रीणनम् सखे तर्पयन्त्यङ्गमा विश्वम् एते पृथुकतण्डुलाः इति मुष्टिम् सकृज्जग्ध्वा द्वितीयाम् जग्धुमाददे तावत् श्रीजगृहे हस्तम् तत्परा परमेष्टिनः एतावतालम् विश्वात्मन् सर्वसम्पत्समृद्धये अस्मिन् लोके तवामुष्मिन् पुंसस्त्वम् उत्तोषकारणम् ब्राह्मणस्ताम् तु रजनीमुषित्वाच्युतमन्दिरे भुक्त्वा पीत्वा सुखम् मेने आत्मानम् स्वर्गतम् यथा स्वभूते विश्वभावेन सुसुखेनाभिवन्दितः जगाम स्वालयम् तात पत्यनुव्रज्य नन्दितः सशालद्वादनम् कृष्णात् न तु याचितवान् स्वयम् स्वगृहायाम् प्रीतो गच्छन् महद्दर्शन निर्वृतः अहो ब्रह्मण्यदेवस्य दिष्टा ब्रह्मण्यतामया यद्दरिद्रतमो लक्ष्मीवसिष्ठो बिभ्रतो रसि क्वाहम् दरिद्रः पापीयान् क्व कृष्टः शीलिकेतनः ब्रह्मबन्धुरिति स्वाहम् बाहुभ्या परिरम्बितः विवासितप्रियाजुष्टे पर्यङ्के भ्रातरो यथा महिष्यावीचितश्रान्तः वालव्यजनहस्तया शुश्रूषया परमया भारसंवाहनादिभिः पूजितो देवदेवेन विप्रदेवेन देववत् स्वर्गापवर्गयोः पुंसाम् रसाया भुवि सम्पदाम् सर्वासामपि सिद्धीनाम् मूलम् तच्चरणार्चनम् अदनोऽयम् धनम् प्राप्य माद्यन्नुच्छेर्न माम् स्मरेत् इति कार्मिको नूनम् धनम् मे भूरिना ददात् इति तत् चिन्तयन्नन्तः प्राप्तोऽञ्जगृहान्तिकम् सूर्यानलेन्दु सङ्काशैः विमानैः सर्वतो वृतम् विचित्रोपवनोद्यानैः कूचद्विजकुलाकुलैः प्रोत्पलकुमुदामोजकल्गार उत्पलवारिभिः दुष्टम् स्वलङ्कृतैः पुंभिः स्त्रीभिश्च हरिणाक्षिभिः किमिदम् कस्य वाक्तानम् कथम् तत् इदमित्यभूत् एवम् मीमां समानम् तम् नरानार्योऽमरप्रभाः प्रत्यगृह्णन् महाभागम् गीतवाद्येन भूयसा पतिमागतमाकर्ण्य पत्न्युद्धर्षाति सम्भ्रमा निश्चक्राम गृहातूर्णम् रूपिणी श्रीरिवालयात् पतिव्रता पतिम् दृष्ट्वा प्रेमोत्कण्ठाश्रुलोचना मीलिताक्षरमद्बुद्ध्या मनसा परिशश्वजे पत्नीमीक्ष्य स्फुरन्तीम् देवीम् वैमानिकीमिव दासीनाम् निष्ककण्ठीनाम् मध्ये भान्तिम् च विस्मितः मध्ये भान्तिम् स विस्मितः क्रीतस्वयम् तया युक्तः प्रविष्टो निजमन्दिरम् मणिस्तम्भशतोपेतम् महेन्द्र भवनम् यथा पयःपेन निपाशय्या दान्तारुक्पपरिच्छदाः पर्यङ्का हेमदण्डानि शामरव्यजनानि च आसनानि च हैमानि पृथूपस्तरणानि च मुक्तानामविलम्बेन वितानानि द्युमन्ति च स्वच्छस्फटिककुड्येषु महामारकतेषु च रत्नदीपाभ्राजमाना ललना रत्नसंयुताः विलोक्य ब्राह्मणस्तत्र समृद्धि सर्वसम्पदाम् तर्कयामास निर्जग्रः स्वसमृद्धिम् महेतुकेन् नूनम् वदैतन्मम दुर्भगस्य शश्वद्दरिद्रस्य समृद्धिहेतुः
महाविभूतेः अवलोकतोऽन्यो नैवोपपद्येत यदुत्तमस्य नन्मब्रुवाणो दिशते समक्षम् याचिष्टवे भूर्यपि भूरि भोजः पर्जन्यवर्तते स्वयमीक्षमाणो दाशार्हकानां शमस्सकामे किञ्चित् करोत्युर्वपि यत् स्वदत्तम् सुहृत्कृतम् कल्पपि भूरिकारि पयोपनीतामृतुकैकमुष्टिम् प्रत्यग्रहीत् प्रीतियुतो महात्मा तस्यैव मे सौहृदसख्यमैत्रे दास्यम् पुनर्जन्मनि जन्मनि स्यात् महानुभावेन गुणानगेन विषञ्जतस्तत्पुरुषः प्रसङ्गः भक्ताय चित्रा भगवान् हि सम्पदो राज्यम् विभूतेन समर्थयत्यजः अदीर्घबोधाय विचक्षण स्वयम् पश्यन् निपातम् धनिना मदोद्भवम् इत्थम् व्यवसितो बुद्ध्या वक्तुयो अतीव जनार्दने विषयाजायत्यक्षन् बुभुजेनातिलम् पटः तस्य वै देवदेवस्य हरेर्यज्ञपतेः प्रभोः रावणाः प्रभवो देवम् न तेभ्यो विद्यते परम् एवम् स विप्रो भगवत्सुहृत्तदा दृष्ट्वा स्ववृत्ते रचितम् पराजितम् तद्यानवेगोद्गृदितात्मबन्धनः तद्धामलेभे चिरतः सदाम् गतिम् एतद्ब्रह्मण्यदेवस्य श्रुत्वा ब्रह्मण्यताम् नरः लब्धभावो भगवते कर्मबन्धाद् विमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पृथुक उपाख्यानं नाम 81तमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।